च कुरुविन्दमणिश्रेणीकनत्कोटीरमण्डिता। अष्टमी चन्द्रविभ्राजदलिकस्थलशोभिता मुखचन्द्रकलङ्काभा मृगनाभिविशेषका। वदनस्मरमाङ्गल्या गृहतोरणचिल्लिका वक्त्रलक्ष्मी परिवाहा चलन्मीनाभलोचना। नवचम्पकपुष्पाभा नासादण्डविराजिता ताराकान्तितिरस्कारी नासाभरणभासुरा। कदम्बमञ्जरी क्लृप्ता कर्णपूरमनोहरा ताटङ्कयुगलीभूता तपनोडुपमण्डला। पद्मरागशिलादर्शा परिभाविकपोलभूः नवविद्रुमबिम्बश्रीनिक्यारिरधनच्चदा। शुद्धविद्याङ्कुराकारा द्विजपङ्क्तिद्वयोज्ज्वला कर्पूरवीटिका मोदा समाकर्षदिगन्तर। निजसल्लापमाधुर्या विनिर्भर्सितकच्छपी मन्दस्मितप्रभापूरा मज्जत्कामेशमानसा। अनाकलितसादृश्या चुबुकश्रीविराजित कामेशबद्धमाङ्गल्या सूत्रशोभितकन्धरा। कनकाङ्गदकेयूरकमनीयभुजान्विता रत्नग्रैवेयचिन्ताकलोलमुक्ताफलान्विता। कामेश्वरः प्रेमरत्नामणिप्रतिपणस्तनी नाभ्यालवालरोमाली लताफलकुचद्वयी। लक्षरोमलताधारा तासमुन्नेयमध्यमा स्तनभारदलन्मध्या पट्टबन्धवलित्रया। अरुणारुणकौसुम्भवस्त्रभास्वत्कटीतटी रत्नकिङ्किणिकारम्या रशनाधामभूषिता। कामेशज्ञातसौभाग्यामार्दवोरुद्ध।